Namaste. I will be presenting Apita Kuchamba Stava, a stotra composed by Sri Appaya Dikshita. It is said that once when Sri Appaya Dikshita was visiting Tiruvannamalai to have a darshan of Lord Arunachaleshwara and Goddess Apita Kuchamba or Unnamulayamman, he was down with high fever. Out of immense devotion towards the Lord and the Goddess, he composed this particular stotra and he was immediately relieved of his fever. Similarly, it is said that any devotee who chants this stotra with utmost devotion is relieved of fever or any other ailment. When the world is suffering from this pandemic, let us all come together and chant and pray to the Goddess for universal well-being. आनंद सिंधु लहरीम अमृतांशु मौलेह आसे विनाम अमृत निर्मित वर्ति मक्ष्णोह आनंद वल्लिवित तीर अमृतार्द्र गुच्छम अम्ब स्मराम्यहम अपीत कुचेव पुस्ते निर्निद्र कोकनद कोमल कांतमंब नित्यं सुधानिकर वर्षिपदं त्वदीयं मूर्छाकर ज्वर रुजा ममता पितस्य मूर्ध्निक्षणं सकृद पीत कुचे निधेहि शीतांशु कोटि सुषमा शिशिरैः कटाक्षैः अव्याज भूत करुणारस पूरपूर्णैः कर्पूर धूलिमिव दिक्षु समाकिरद्भिः अम्बक्षणं स्नपयमाम् अरुणाद्रिमान्ये आविर्भव क्षणमपीत कुचे पुरस्तात् अम्बज्वरेण महता ममतापितस्य येन त्वदङ्घ्रिरुचिजालसुधा प्रवाहे मग्नस्तदैव तनुतापममुं त्यजेयम् नानाविधैर्नलिनजातलिपिप्रक्लिप्तैः आनीतमूर्च्छमधिकं क्षुभितैर्ज्वराद्यैः आश्वासय क्षणमपीतकुचे कराग्रक्रीडा कनत्कनकहल्लकसौरभीण कण्ठे विषं विषमुचो भुजगाः कपर्दे पार्श्वे च भूतपतयः प्रमथाश्च भीमाः शोणी च लेशम् उपसृत्य भजेत को वा न स्यात्तवाम्ब सविधे यदि सन्निधानम् शक्तिर्जगज्जनन पालन भञ्जनेषु भोगेषु दिव्यमहिषी तरुणेन्दुमौलेः सिद्धिकर प्रणयिनी तव सन्निधानम् यन्नासि तस्य तदपीत कुचे न जाने त्वं साक्षिणी प्रलय भैरव ताण्डवानां त्वं शेषिणी सहरिधातृ चराचराणां त्वं मोचिनी सकल संसृति जालकानां त्वा ब्रह्म संविदम् अपीत कुचे नमामी